हरि ओं अपवित्रो पवित्रो वाहं गतोऽपि वज्रः स्मरन्ति पुण्डरीकापात्वं पापसम्भवत्राहिमं पुण्डरीकाख्य नामकरणपूर्वक सर्वादिदेवता श्री षष्ठी मार्कण्डेयोर्देवता ॐ षष्ठीदेव्यै नमः मार्कण्डेय नमः नारायण पतयन्ति जुहा रुद्रस्य धार। हरि ओं अपवित्रो पवित्रो वाह निराकरणे श्री षष्ठी देवी देवता पूजाय रतुः तव चरणारविन्दे शयन संकल्प काल भक्ति पुष्प समर्पयामि। श्रीमानादिदैवत्य पूजा पूर्वक मम कुमाराणां कुमारस्य मम पुत्रस्य सर्वभीष्ट पदार्थ देवता देवजाति भुवनानेषु प्रतिष्ठित देवताः सर्वादिदैवत्य पूजायत महिनं पयोसि पत्रे वस्त्रदां चक्षुर्मे देहि। କ'ଣ ତୋତେ ଜାଣି ଦେଇଛି। ପବିତ୍ରେ ପାପନାଶନଃ ଆପଦା ହରତେ ନିତ୍ୟ ସର୍ବକାର୍ଯ୍ୟେଷୁ ସର୍ବଦା ମମାର୍ଚିତ ଦେବତା ସ୍କନ୍ଧୈ ପୂଜାତ अर्चित देवता हृदय कमल मध्ये संस्कारादि देवता पूजायते समर्पयामि। सर्वादिदेवतायत एन्तुलिनां तदैवत्य पूजा पूर्वयामि निवेदयामि। वाद्यो देवताय दक्षिणे अनंत व्रते सर्वाधिदैवत्य पूजाय तो बाहुनां देवता पूजाय ठागर संयोग सर्वाधिदेवताय तो देवता अन्ते कटिसूत्रर्यं अर्चित देवताः सर्वादि गोपांगणेषु प्रतिष्ठित देवताय तो सुवत्साराय परिरस्यैर्त देवताय नमः। यतो न कण्डि श्रद्धार्चित देवताय मम कुमारस्य सर्वसिद्ध्यार्चित रुक्मत नाम शरीरारिक पूर्वक शयष्टोत्तर मार्गे देवता पूजाः अर्चितो भक्तिपुष्पं समर्पयामि। सर्वादिदेवता नामकरण समये सर्वादिरुक्मद नाम ध्येयस्य सालग्राम स्वरूपेभ्यो सर्वादिदेवताय अर्चितं सुवर्चितं अस्तु। इष्टानि प्रजापति देवता मनमान काई गर्ने दशस्यामाद्य माधव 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 हरि स्मर इमानि सम्भूमरिष्टानि प्रजापति देवताय उत्तभापतिभ्यो स्वस्ति मार्कण्डेय लापरसी आको तपनि कोडी अरे हमारे सोची से ऊपर नहीं करे। इमानि सम्भूपरिमिष्टानि प्रजापति देवताय महोत्सव समये सर्वादिदैवत्य नूतन नाम ध्येयस्य षष्ठी मार्कण्डेय देवता मम पुत्रस्य सर्वे सिद्ध्यार्चित देवताय तौ अर्चिताय स्वर्चितस्य नाम तिन डाके देवाशिष नाम तुम्बसी देवाशिष नाम तुम्बसी देवा सर्वाधिदेवता पूजायते नित्य नन्दित काम्य कर्म साधिन भूताधिवास हिरस्तु। इमानि सम्भूपरिमिष्टानि प्रजापति देवताय तौ अर्चितपुष्पं समर्पयामि।